శ్రీ శ్రీగురుభ్యో నమ శ్రీ సూర్యకవచస్తోత్రం ఈ సూర్యకవచస్తోత్ర పారాయణాన్ని చేయటం వల్ల సకల విధాలైన రోగాల నుండి విముక్తి దీర్ఘాయుస్సు సకల సౌఖ్యాలు కలగడం అష్టైశ్వర్యాలు సిద్ధించడం లభిస్తుంది శ్రీ యాజ్ఞవల్క్యవాచ శృణుష్వ ముని శార్దూల సూర్యస్ కవచం శుభం శరీరారోగ్యదం దివ్యం సర్వసౌభాగ్యదాయకం దేదీప్యమానముకుటం स्फुरन्मकुरकुण्डलम् ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मेमितद्युतिः नेत्रे दिनमनिः पातु श्रवणे वासरेश्वरः घ्राणं घर्मघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्दौ प्रभाकरः पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके ददाति यः करेत्तस्य वश्यगा सर्वसिद्धयः सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं च विन्दति इति श्रीयाज्ञवल्क्यकृत श्रीसूर्यकवचस्तोत्रं सम्पूर्णम्